अन्धे अन्दिनि नमः, वृन्दे वृन्दिनि नमः, जम्बे जम्बिनि नमः, मोहे मोहिनि नमः, स्तम्भे स्तम्भिनि नमः। सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वभावच्छन्दसस्सूपगतनिजिह्वास्तम्भनं गुरु गुरु शीघ्रं वश्यं गुरु गुरु। ऐं क्लौं टह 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 अस्त्राय फट् स्वाहा। इदं महावराहि देवताय स्वाहा। वस्त्रार्थं समर्पयामि। पूर्णाहुति उत्तमं सर्वं वैभोः पूर्णाहुति। ॐ पूर्णमदं पूर्णमिदं पूर्णमिदश्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। समर्पणं शिष्यादिवृत्तगोप्तात्मं गुहानस्मृतं जपं सिद्धिर्भवतु मे देवे त्वत्प्रसादान्मयि स्थिरा। इदं महावाराहि देवतायै नमः स्वाहा। माङ्गल्यं समर्पयामि स्वाहा। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधने शरण्ये त्र्यम्बके देवी महावाराहि स्वाहा। माङ्गल्यार्थं समर्पयामि स्वाहा। इदं वाराहि देवतायै नमः। हरिद्रागन्धं समर्पयामि स्वाहा। इदं वार्तानि देवतायै नमः स्वाहा। कुङ्कुमाचूर्णं समर्पयामि स्वाहा। इदं महावाराहि देवतायै इदं नमः। गन्धं कल्पयामि स्वाहा। गन्धस्तोत्रे तलनानन्दं समर्पयामि स्वाहा। इदं எல்லாருக்கையும் ஒரு ஒரு கருத்து கொடுத்தேன், எல்லாருக்கும் ஒரு ஒரு கருத்து கொடுத்தேன்। इदं वाराहि देवतायै नमः स्वाहा। इदं महावाराहि देवतायै इदं नमः। सर्वं वाराहि देवतायै इदं नमः। ॐ निरुं वाराहि निरुमुण्डन्तभैरवी श्री पादुकाभ्यां नमः। ऐं नमो भगवते पुष्करणे महामाये महानिद्रे सकलपशुजन मनचक्षु पुष्करण्यां गुरुगुरुं फट् स्वाहा। इदं वाराहि देवतायै नमः स्वाहा। इदं महावाराहि देवतायै इदं नमः। ॐ ऐं क्लं वार्तादि देवतायै इदं नमः। इदं महावाराहि नमः स्वाहा। ॐ निरुं वाराहि निरुमुण्डन्तभैरवी श्री पादुकाभ्यां नमः। ओवन्द्रपुष्पर्ण ऐं नमो भगवते पुष्करणे महामाये महानिद्रे सकलपशुजने मनसक्षु पुष्करण्यां गुरुगुरुं फट् स्वाहा। ॐ शिवानन्दवल्ली शत्रुसंहारी ब्रां ह्रीं ब्रूं हुं फट् स्वाहा। ॐ निरुं वाराहि निरुमुण्डन्तभैरवी श्री पादुकाभ्यां स्वाहा। ॐ ऐं नमो भगवते पुष्करणे महामाये महानिद्रे सकलपशुजने मनसक्षु पुष्करण्यां गुरुगुरुं फट् स्वाहा। गुरुगुरुं फट् स्वाहा। ॐ शिवानन्दवल्ली शत्रुसंहारी ब्रां ह्रीं ब्रूं हुं फट् स्वाहा। ॐ निरुं वाराहि निरुमुण्डन्तभैरवी श्री पादुकाभ्यां नमः। ऐं नमो भगवते पुष्करणे महामाये महानिद्रे सकलपशुजन मनसक्षु पुष्करण्यां गुरुगुरुं फट् स्वाहा। इदं वाराहि देवतायै नमः। इदं महावाराहि नमः स्वाहा। ॐ देवदेव महादेव அப்படியே எல்லாருக்கும் ஒரு ஒரு கட்டு, எல்லாருக்கும் ஒரு ஒரு கட்டு। ஓம் தேவதேவ மகாதேவ பிரஜாபத்ய மகேஸ்வரா கருணாகர தேவேஷா பக்தானுகிரகதாரா। குழந்தைங்களுக்கெல்லாம் வேண்டாம்। ஓம் மகாவாராகி தேவதாய ஸ்வாஹா। தேவதேவ மகாதேவ பிரஜாபத்ய மகேஸ்வரா கருணாகர தேவேஷா பக்தானுகிரகதாரா அஷ்டோத்தரம் சதம் சாஸ்யம் மகாலட்சுமி தேவதா। ஓம் வந்தே பத்மகராம் பிரசன்னவதனாம் சௌபாக்கியராம் பாக்கியராம் ஹஸ்தாभ्याம் அபயப்பிரதாம் நானாவிதே பூஷிதாம் பக்தாவிஷ்டவரப்பிரதாம் ஹரிஹரே பிரம்மாதிவிசேவிதாம் பார்ஸ்வே பங்கஜே பத்மநிலையுக்தாம் சதா சத்வே சரணிகஜனே சரோதஹஸ்தே சரோதனாம் சுகதந்த மாயே சோதே பகவதே வல்லுவதே திரிகோணபூதபதே பிரசீதமஹாபிரியாம்। ஓம் மகாவாராகி தேவதாய ஸ்வாஹா। வார்த்தாதி தேவதாய நமः। ஓம் பிரதமம் பாரதி நாமபூர்வி சரஸ்வதி பூஜ்யம் சாரதா தேவி சதுர்த்திரம் ஹம்சவாகனே பஞ்சமம் ஜகதித்யாதா षष्ठमं वागीश्वरी तदा सप्तमं कुन्दुप्रोक्ता अष्टमं ब्रह्मचारिणी नवमं दूरमादासदशं वरदायिनी एकादशं चन्द्रराविद्रसं भुवनेश्वरी द्वादशैतानि नमामि। लक्ष्मीं सम्पूज्य हेतरे श्रीलक्ष्मी भवेत्। पुत्रदातविनीसर विश्वरूपस्य पादस्य पद्मे पद्मालये सुते सरस्वतः पाहि मां देवी महावाराहि नमोस्तुते। इदं वार्तादि देवतायै इदं नमः। इदं महावाराहि देवतायै नमो नमः। सर्वं वाराहि देवतायै इदं नमः। ॐ क्लीं वासांसपुष्पवाणी बालमोहिनी क्लीं सौं मोहय मोहय हुं स्वाहा। ॐ वाराहि देवतायै इदं नमः। ॐ कुण्डलीपुरवासने चण्डमुण्डविनाशने सत्यविश्व मनोन्मणि वाराहि नमोस्तुते। अष्टलक्ष्मीस्वरूपिणि अष्टदारिद्र्यनाशिनि इष्टराज्यप्रदायिनि महावाराहि नमोस्तुते। ॐ राजराजेश्वरी स्वरूपिणि सर्वाभरणभूषणि दुष्टग्रहनिवारिणि महावाराहि नमोस्तुते। ॐ श्यामलाय विद्महे हलहस्ताय धीमहि तन्नो वाराहि प्रचोदयात्। इदं वाराहि देवताय नमः। भक्षणान्तं समर्पयामि स्वाहा। इदं वाराहि इदं नमः। इदं महावाराहि देवतायै नमो नमः। इदं वाराहि देवतायै नमो नमः। फलं समर्पयामि स्वाहा। इदं महावाराहि स्वाहा। ॐ तिरुवाराहि निरुमुण्डन्तभैरवी श्रीपादुकाभ्यां स्वाहा। ॐ ऐं नमो भगवते त्रिस्करणे महामाये महानिद्रे सकलपदुजने मनसक्षो त्रिस्करण्याम्ब गुरुगुरुः स्वाहा। मणि विरोधपूर्वक स्वाहा। कर्पूरं समर्पयामि स्वाहा। वार्तादिदेवतायै इदं नमः। सर्वं वाराहि इदं नमः। वार्तादिदेवतायै नमो नमः। सर्वं वाराहि देवतायै इदं नमः। महावाराहि परिपूर्णकृपाकराक्ष फलप्राप्तिसिद्धिरस्तु। अस्मद्वाराहि देवतायै नमो नमः। सर्वं वाराहि देवतायै इदं नमः। इदं महावाराहि देवतायै नमो नमः। वार्तादिदेवतायै इदं नमः। सर्वं वाराहि देवतायै इदं नमः। इदं महावाराहि देवतायै नमो नमः। ताम्बूलं समर्पयामि स्वाहा। इदं वार्तादिदेवतायै नमो नमः। ॐ महावाराहि नमः स्वाहा। मङ्गलं भगवान् विष्णु मङ्गलं विसूनः मङ्गलं पुण्डरीकाक्ष मङ्गलं जगत्प्रजा लालस्तेषां श्रेयस्तेषां भुजस्तेषां पराभवः देशामध्ये वरस्यामध्ये हृदयेष्वपि जनार्दनः मङ्गलं कौसलेन्द्राय महनीयगुणात्मने चक्रवर्तिकमलजाय सारस्वाय मङ्गलम्। इदं महावाराहि देवतायै नमो नमः। निरुवाराहि निरुमुण्डन्तभैरवी श्रीपादुकाभ्यां नमः। ऐं नमो भगवते त्रिस्करणे महामाये महानिद्रे सकलपदुजने मनसक्षु त्रिस्करण्याम गुरुगुरुः स्वाहा। इदं वार्तादिदेवतायै नमः स्वाहा। ॐ अरुणचन्द्रकायै रञ्जितैकामहासा विक्रयपरिगा पुस्तका पीयहस्ता चिदम्बरकराम्यं पुल्लगल्लादसमस्ता निवसतु हृदि बाला नित्यकल्याणशीला बालासने पुस्तका पादहस्ता बालां भजे ललितां कुमारीं कुमारकेलिलोलां नमामि गौरीं नववसुदेशां। इदं वाराहि देवतायै बलिं समर्पयामि। इदं बलिं समर्पयामि। वार्तादिदेवताय नमः। निरुवाराहि निरुमुण्डन्तभैरवी श्रीपादुकाभ्यां स्वाहा। इदं महावाराहि देवतायै नमः स्वाहा। वार्तादिदेवतायै स्वाहा। ॐ शिक्षान्तिशिक्षभोक्तार्थं गृहास्मत्कृतं जपं सिद्धिर्भवतु मे देवे त्वत्प्रसादान्मयि स्थिरा। ॐ समर्पणं शिक्षान्तिशिक्षभोक्तार्थं गृहास्मत्कृतं जपं सिद्धिर्भवतु मे देवे त्वत्प्रसादान्मयि स्थिरा। इदं नमः। सर्वं वाराहि देवतायै नमः स्वाहा। इदं महावाराहि अम्बिकायाः परिपूर्णकृपाकराक्ष फलप्राप्तिसिद्धिरस्तु। गुरुगुरुः स्वाहा। इदं महावाराहि स्वाहा। ॐ क्लीं पातालिकपुष्पवाणी बालमोहिनी क्लीं सौं मोहय मोहय हुं स्वाहा। इदं वार्तादिदेवतायै नमः स्वाहा। इदं महावाराहे नमः। ॐ अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणी। अमृतं स्रावे स्रावे स्वाहा। इदं वाराहि देवतायै नमः स्वाहा। महावाराहो वनस्पतिविवेटिकै गण्डादै सुमनौभिः सकलागसंयुक्तं धूपोऽयं प्रदीप्यता साक्षात् ज्योतिः नीरांशगन्धम् आचमनीं समर्पयामि। यो यो प्रचोदयात्। ॐ प्राणाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, शक्तिकर्मणे ब्रह्मणे स्वाहा। कदलीफलनैवेद्यं निवेदयामि। तस्यापि सर्वं गण्डादै सुमनौभिः सकलागसंयुक्तं धूपोऽयं प्रदीप्यता साक्षात् ज्योतिः धूपो राजाधिराजाय प्रसिद्धदायिने नमो विष्णुनाय भूमहे समे कामां कामकामाय विष्णुं कामेश्वरो विष्णुवराय कुबेराय विष्णुवराय महाराजाय ते नमः। ॐ मङ्गलं भगवान् विष्णु, मङ्गलं विष्णुनः, मङ्गलं पुण्डरीकाक्षे, मङ्गलं गरुडध्वजा, रामस्तेषां आस्थानि देवतायै नमः। सर्वं वाराहि देवतायै नमो नमः। ॐ मङ्गलं कौसलेन्द्राय महनीय गुणात्मने शक्रवर्तितनोजाय सार नमो नमः। यरुवाराहि यरुमन्तभैरवी श्री पादुकाभ्यां स्वाहा। प्रसिद्धसाय नमो वयं विष्णुनाय कुर्महे समे कामां कामकामाय नित्यं कामेश्वरो विष्णुवराय कुबेराय विष्णुवराय महाराजाय ते नमः। वाराहि देवतायै नमो नमः।